अस्य श्री बृहस्पतिकवचस्तोत्र महामन्त्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता अं बीजं श्रीं शक्तिः क्लीं कीलकं मम बृहस्पतिप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। गां अङ्गुष्ठाभ्यां नमः, गीं तर्जनीभ्यां नमः, गूं मध्यमाभ्यां नमः, गैं अनामिकाभ्यां नमः, गौं कनिष्ठिकाभ्यां नमः, गः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। गां हृदयाय नमः, गीं शिरसे स्वाहा, गूं शिखायै वषट्, गैं कवचाय हुं, गौं नेत्रत्रयाय वौषट्, गः अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। तप्तकाञ्चनवर्णाभं चतुर्भुजः समन्वितं दण्डाक्षसूत्रमालां च कमण्डलुवरान्वितं पीताम्बरधरं देवं पीतगन्धानुलेपनं पुष्परागमयं भूष्णुं विचित्रमकुटोज्ज्वलं स्वर्णाश्वरथमारूढं पीतध्वजः सुशोभितं मेरुं प्रदक्षिणं कृत्वा गुरुदेवं समर्चयेत्। अभीष्टवरदं देवं सर्वज्ञं सुरपूजितं सर्वकार्यार्थसिद्ध्यर्थं प्रणमामि गुरुं सदा। कवचम्। बृहस्पतिशिरः पातु ललाटं पातु मे गुरुः, कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः, नासां पातु सुराचार्यो जिह्वां मे वेदपारगः, मुखं मे पातु सर्वज्ञो भुजौ पातु शुभप्रदः, करौ वज्रधरः पातु वक्षौ मे पातु गीष्पतिः, स्तनौ मे पातु वागीश कुक्षिं मे शुभलक्षणः, नाभिं पातु सुनीतिज्ञ कटिं मे पातु सर्वदः, ऊरू मे पातु पुण्यात्मा जङ्घे मे ज्ञानदप्रभुः, पादौ मे पातु विश्वात्मा सर्वाङ्गं सर्वदा गुरुः, य इदं कवचं दिव्यं त्रिसन्ध्यासु पठेन्नरः सर्वान् कामानवाप्नोति सर्वत्र विजयी भवेत् सर्वत्र पूज्यो भवति वाक्पतिश्च प्रसादतः। ॐ अस्य श्री बृहस्पतिकवचस्तोत्र महामन्त्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता अं बीजं श्रीं शक्तिः क्लीं कीलकं मम। बृहस्पतिप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। गां अङ्गुष्ठाभ्यां नमः। गीं तर्जनीभ्यां नमः। गूं मध्यमाभ्यां नमः। गैं अनामिकाभ्यां नमः। गौं कनिष्ठिकाभ्यां नमः। गः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। गां हृदयाय नमः। गीं शिरसे स्वाहा। गूं शिखायै वषट्। गैं कवचाय हुं। गौं नेत्रत्रयाय वौषट्। गः अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। तप्तकाञ्चनवर्णाभं चतुर्भुजः समन्वितं दण्डाक्षसूत्रमालां च कमण्डलुवरान्वितं पीताम्बरधरं देवं पीतगन्धानुलेपनं पुष्परागमयं भूष्णुं विचित्रमकुटोज्ज्वलम् स्वर्णाश्वरथमारूढं पीतध्वजः सुशोभितं मेरुं प्रदक्षिणं कृत्वा गुरुदेवं समर्चयेत्। अभीष्टवरदं देवं सर्वज्ञं सुरपूजितं सर्वकार्यार्थसिद्ध्यर्थं प्रणमामि गुरुं सदा। कवचम्। बृहस्पतिशिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मेऽभीष्टदायकः। नासां पातु सुराचार्यो जिह्वां मे वेदपारगः। मुखं मे पातु सर्वज्ञो भुजौ पातु शुभप्रदः। करौ वज्रधरः पातु वक्षौ मे पातु गीष्पतिः। स्तनौ मे पातु वागीश कुक्षिं मे शुभलक्षणः। नाभिं पातु सुनीतिज्ञ कटिं मे पातु सर्वदः। ऊरू मे पातु पुण्यात्मा जङ्घे मे ज्ञानदप्रभुः। पादौ मे पातु विश्वात्मा सर्वाङ्गं सर्वदा गुरुः। य इदं कवचं दिव्यं त्रिसन्ध्यासु पठेन्नरः सर्वान् कामानवाप्नोति सर्वत्र विजयी भवेत्। सर्वत्र पूज्यो भवति वाक्पतिश्च प्रसादतः। ॐ अस्य श्री बृहस्पतिकवचस्तोत्र महामन्त्रस्य ईश्वरऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता अं बीजं श्रीं शक्तिः क्लीं कीलकं मम बृहस्पतिप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। गां अङ्गुष्ठाभ्यां नमः। गीं तर्जनीभ्यां नमः। गूं मध्यमाभ्यां नमः। गैं अनामिकाभ्यां नमः। गौं कनिष्ठिकाभ्यां नमः। गः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। गां हृदयाय नमः। गीं शिरसे स्वाहा। गूं शिखायै वषट्। गैं कवचाय हुं। गौं नेत्रत्रयाय वौषट्। गः अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। तप्तकाञ्चनवर्णाभं चतुर्भुजः समन्वितं दण्डाक्षसूत्रमालां च कमण्डलुवरान्वितं पीताम्बरधरं देवं पीतगन्धानुलेपनं पुष्परागमयं भूष्णुं विचित्रमकुटोज्ज्वलं स्वर्णाश्वरथमारूढं पीतध्वजः सुशोभितं मेरुं प्रदक्षिणं कृत्वा गुरुदेवं समर्चयेत्। अभीष्टवरदं देवं सर्वज्ञं सुरपूजितं सर्वकार्यार्थसिद्ध्यर्थं प्रणमामि गुरुं सदा। कवचम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। नासां पातु सुराचार्यो जिह्वां मे वेदपारगः। मुखं मे पातु सर्वज्ञो भुजौ पातु शुभप्रदः। करौ वज्रधरः पातु वक्षौ मे पातु गीष्पतिः। स्तनौ मे पातु वागीश कुक्षिं मे शुभलक्षणः। नाभिं पातु सुनीतिज्ञ कटिं मे पातु सर्वदः। ऊरू मे पातु पुण्यात्मा जङ्घे मे ज्ञानदप्रभुः। पादौ मे पातु विश्वात्मा सर्वाङ्गं सर्वदा गुरुः। य इदं कवचं दिव्यं त्रिसन्ध्यासु पठेन्नरः सर्वान् कामानवाप्नोति सर्वत्र विजयी भवेत्। सर्वत्र पूज्यो भवति वाक्पतिश्च प्रसादतः। ॐ अस्य श्री बृहस्पतिकवचस्तोत्र महामन्त्रस्य ईश्वर ऋषिः अनुष्टुप् छन्दः बृहस्पतिर्देवता अं बीजं श्रीं शक्तिः क्लीं कीलकं मम बृहस्पतिप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। गां अङ्गुष्ठाभ्यां नमः। गीं तर्जनीभ्यां नमः। गूं मध्यमाभ्यां नमः। गैं अनामिकाभ्यां नमः। गौं कनिष्ठिकाभ्यां नमः। गः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। गां हृदयाय नमः। गीं शिरसे स्वाहा। गूं शिखायै वषट्। गैं कवचाय हुं। गौं नेत्रत्रयाय वौषट्। गः अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। तप्तकाञ्चनवर्णाभं चतुर्भुजः समन्वितं दण्डाक्षसूत्रमालां च कमण्डलुवरान्वितं पीताम्बरधरं देवं पीतगन्धानुलेपनं पुष्परागमयं भूष्णुं विचित्रमकुटोज्ज्वलं स्वर्णाश्वरथमारूढं पीतध्वजः सुशोभितं मेरुं प्रदक्षिणं कृत्वा गुरुदेवं समर्चयेत्। अभीष्टवरदं देवं सर्वज्ञं सुरपूजितं सर्वकार्यार्थसिद्ध्यर्थं प्रणमामि गुरुं सदा। कवचम्। बृहस्पतिः शिरः पातु ललाटं पातु मे गुरुः। कर्णौ सुरगुरुः पातु नेत्रे मे भीष्टदायकः। नासां पातु सुराचार्यो जिह्वां मे वेदपारगः। मुखं मे पातु सर्वज्ञो भुजौ पातु शुभप्रदः। करौ वज्रधरः पातु वक्षौ मे पातु गीष्पतिः। स्तनौ मे पातु वागीश कुक्षिं मे शुभलक्षणः। नाभिं पातु सुनीतिज्ञ कटिं मे पातु सर्वदः। ऊरू मे पातु पुण्यात्मा जङ्घे मे ज्ञानदप्रभुः। पादौ मे पातु विश्वात्मा सर्वाङ्गं सर्वदा गुरुः। य इदं कवचं दिव्यं त्रिसन्ध्यासु पठेन्नरः सर्वान् कामानवाप्नोति सर्वत्र विजयी भवेत्। सर्वत्र पूज्यो भवति वाक्पतिश्च प्रसादतः। इति ब्रह्मवैवर्तपुराणे उत्तरखण्डे बृहस्पतिकवचं सम्पूर्णम्।